कर्मणां प्रजया धनेन त्यागेनैके अमृतत्वमानशुः हरेण नाकन्निहिरगुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चित ्यमारोग्यमाविधाच्चोभामानम् महीयते धान्यम् धनम् पशुम् बहुपत्र लाभम् शतसंवत्सरम् दीर्घायुः शतमानम् भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शारदा चन्द्रमूलेश्वर देवतानुग्रह प्रसाद सिद्धिरस्तु ्यमारोग्यमाविधाच्चोभामानम् महीयते धान्यम् धनम् पशुम् बहुपत्र लाभम् शतसंवत्सरम् दीर्घायुः शतमानम् भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शारदा चन्द्रमूलेश्वर देवतानुग्रह प्रसाद सिद्धिरस्तु Gracias.